ारायणा अखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् इरुपद् प्रियव्रतस्य प्रियपुत्रभूतात् आनीन्द्रराजाद् उथितो हिनाभिः त्वाम् दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यैः कृतयत्नकर्मा तत्र मुनीश्वरैस्त्वम् राज्ञस्वतुल्यम् सुतमर्प्यमानक स्वयम् जनिष्येऽहमिति ब्रुवानक तिरोददा बर्हिषि विश्वमूर्ते नापि प्रियायामदेरुदेव्याम् त्वमंशदोऽभूद् ऋषभाभिधानक अलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदक त्वयि त्रिलोकी निथायनाभिः सह मेरुदेव्या तपोवनम् प्राप्य भवन्निषेवी गधः किलानन्दपदम् पदम् ते इन्द्रस्तुदुत्कर्षः कृदादमर्षाद् ववषमास्मिन् अचनाभवशे यदा तदा त्वम् निचयोगशक्त्या स्ववर्षमेनद्भिददाख सुवर्षम् जितेन्द्रदत्ताम् कमनीं जयन्तीम् अदोद्वहन् आत्मरताशयोऽपि अजीजनस्तत्र शतम् तनूजान् येषाम् चिदीशो भरदोऽग्रजन्मा नवाबवन् योगिवरान् अवान्ये त्वपालयन् बारदवर्षगण्डान् सैखातुशीदिः तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुदेभ्योदः मुनीन्द्रमध्ये विरक्तिबक्थ्यन्विधमुक्तिमार्गम् स्वयङ्गदः पारमहंस्यवृत्तिम् अथा जडोन्मत्तः पिशाचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्य विहारहीनो विचचारकृत्स्नाम् महीम् अहीनात्मरसाभिलीलक शयुव्रतम् गोमृगकाकचर्याम् चिरम् चरन्नाप्य परम् स्वरूपम् दवाहृताघ कुटकाचले त्वम् तापान् ममा नारायणा अखिल गुरो भगवन् नमस्ते हरे कृष्णा नारायण नारायण नारायण